परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। माता विषण्णा चन्द्रा च पीता भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मनाः प्रत्ययस्वभावात्। कङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं कुटिलालकसंयुक्तं पूर्णचन्द्रनिवासं पद्मपत्राक्षं नीलधीमोतसन्निभं यादवानां शिवं कृष्णं वन्दे जगद्गुरुं श्रीवत्साङ्कं महोरस्कं वनमाला विराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं। रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं कुटिलालकसंयुक्तं पूर्णचन्द्रनिवारणं पत्राक्षं नीलधीमोतसन्निभं यादवानां शिरोरत्नं महोरस्कं वनमाला विराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं। देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। आदशीपुष्पसङ्काशं हारनूपुरशोभितं रत्नकङ्कणदेवं कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुवासं चतुर्भुजं पद्माक्षं नीलधीमोतसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मिणीकेन संयुक्तं पीताम्बरसुशोभितम् अवाक्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानां कुचद्वन्द्वं कुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्साङ्कं।